देखो तुम्हारा जो है शोध का विषय क्या है? संस्कृत साहित्य से संक्षिप्त इतिहास का विषय वर्तते संस्कृत साहित्य से संक्षिप्त इतिहास। संस्कृत साहित्य से संक्षिप्त इतिहास। अस्मिन् विषये भारतीय वाङ्मये संस्कृत साहित्य से किमपि लोकोत्तरं वैशिष्ट्यं वर्तते इति सर्वे जानन्ति। कथनस्य आशयः वर्तते कि भारतीय वाङ्मयं यत् वर्तते यानी भारते यानि वाङ्मयानि सन्ति तेभ्यः सर्वेभ्यः वाङ्मयेभ्यः संस्कृत वाङ्मयं समृद्धं वर्तते इति ज्ञातं, विस्तृतं समृद्धं वर्तते। संस्कृत साहित्यस्य संक्षिप्त इतिहासः। अत्र संस्कृत साहित्यस्य को अर्थः? तो संस्कृत साहित्यस्य प्रयोगः संकुचिते अर्थे व्याप्ते अर्थे च भवति। यदा संस्कृत साहित्यस्य संकुचिते अर्थे प्रयोगं कुर्मः वयं तदा तु यथा साहित्याचार्यं कृतवान् या साहित्याचार्य कक्षाम् उत्तीर्णवान् या अहं साहित्यं पठामि तो एतेन ज्ञायते यत् साहित्यम् इत्युक्ते काव्यशास्त्रम्। तर्हि संकुचितः अर्थः अभवत् यतोहि सः तु एकः विषयः वर्तते। व्याप्के अर्थे यदा संस्कृत साहित्यस्य प्रयोगं कुर्मः तर्हि व्याप्के अर्थे भवति यत् संस्कृत वाङ्मये ये केचन ग्रन्थाः वर्तन्ते यानि कानि शास्त्राणि सन्ति तेषां सर्वेषां ग्रन्थानां तेषां सर्वेषां शास्त्राणां च बोधः भवति। यानी संस्कृत साहित्ये कथनेन संस्कृत वाङ्मये ये ग्रन्थाः वर्तन्ते यानि शास्त्राणि सन्ति तेषां सर्वेषां बोधः भवति। अत्र यः शोधविषयः वर्तते संस्कृत साहित्यस्य संक्षिप्त इतिहासः, तो अत्र संस्कृत वाङ्मये ये ग्रन्थाः वर्तन्ते तेषां सर्वेषाम् इतिहासः वर्तते संक्षेपरूपेण। ज्ञातवान्? यथा पश्यतु कथयति कि संस्कृत वाङ्मये द्विविधः ग्रन्थः दृश्यते। द्विविधः ग्रन्थः दृश्यते, एकः पौरुषेयः एकः अपौरुषेयः। तो पौरुषेयः ग्रन्थः कः भवति? तो पुरुषेण रचिताः ये ग्रन्थाः ते पौरुषेयाः। यानी केनचित् पुरुषेण केनचित् जनेन रचिताः निर्मिताः ये ग्रन्थाः वर्तन्ते ते पौरुषेयाः। अपौरुषेयाः के? तो न पौरुषेया अपौरुषेया ये ग्रन्था केनापि पुरुषेण न निर्मिता अपितु साक्षात् ईश्वरात् प्राप्ता। वयं भारतीयाः तथा मन्यामहे। तो यथा वेदाः, तो भारतीयाः वेदाः अपौरुषेयाः इति वदन्ति, अस्ति न वा? परञ्च पाश्चात्य विद्वांसः वेदस्यापि कालः निर्धारितः वर्तते कि सः अपि पौरुषेयः अस्ति। तो ते मन्यन्ते, परञ्च भारतीयाः विद्वांसः वेदाः अपौरुषेयाः न केनापि पुरुषेण जनेन वा लिखिताः साक्षात् ईश्वरात् आगताः प्राप्ताः इति मन्यन्ते। ज्ञातं? तो द्विप्रकारकः ग्रन्थः वर्तते संस्कृत वाङ्मये, एकः पौरुषेयः एकः अपौरुषेयः। अपौरुषेयः ग्रन्थाः वेदाः, अपौरुषेयाः वेदात् भिन्नाः ये ग्रन्थाः सन्ति ते सर्वे पौरुषेयाः। तो जो पश्यतु संस्कृत साहित्ये किं आगतं? वेदाः। तो वेदानां ज्ञानं, वेदानाम् इतिहासः, रामायणम् इति कथनेन अत्र वाल्मीकि रामायणस्य ग्रहणं भवति। वेदाङ्गानि, तो वेदाङ्गानि वेदस्य अङ्गानि वेदाङ्गानि। तो वेदस्य कानि अङ्गानि वर्तन्ते? कति अङ्गानि वर्तन्ते? तो वेदस्य षडङ्गानि सन्ति। तानि कानि? षडङ्गानि वर्तन्ते। तानि कानि? तो व्याकरण, निरूप, शिक्षा, कल्प, ज्योतिष, छंद इति षड अंगानि। माने व्याकरण शास्त्रम, ज्योतिष शास्त्रम, शिक्षा शास्त्रम, कल्प शास्त्रम, निरुक्त शास्त्रम, छंद शास्त्रम षडंगानि वर्तन्ते। तर्हि वेदांगानि पुराणानि वर्तन्ते। 18 पुराणानि सन्ति। 18 इत्युक्ते 18। 18 उपपुराणानि अपि सन्ति। कितने हैं वो? उनका नाम बताइए। मदयम भगयम चैव व्रत्रयम व चतुष्टयम अनापलिंगम पुष्कानि पुराणानि पृथक पृथक।
यानी मकारेण पुराणद्वयं वर्तते, मत्स्य पुराण, मार्कण्डेय पुराण, अद्वयं भकारेण द्वयं वर्तते, पुराणद्वयं, भविष्य पुराण, भागवत पुराण, भ्रत्रयं, भकारेण पुराणत्रयं वर्तते, ब्रह्म पुराण, ब्रह्मांड पुराण, ब्रह्मवैवर्त पुराण, व चतुष्टयं, वकारेण पुराण चतुष्टयं वर्तते, वायु पुराण, वराह पुराण, विष्णु पुराण इत्यादि, वामन पुराण। अनाप इत्युक्ते आकारेण अग्नि पुराण, नास नारद पुराण, व से पद्म पुराण, ली से लिंग पुराण, व से गरुड़ पुराण, नापलिंगम कूष्कानि, कू से कूर्म पुराण, कूष्कानि क से स्कंद पुराण। अष्टादश पुराणानि सन्ति, अष्टादश उपपुराणानि सन्ति, तेषामपि ग्रहणं भविष्यति संस्कृत साहित्य कथनेन। पुनश्च वेदाः चत्वारो, उपवेदाश्च चत्वारः वर्तन्ते, तेषामपि ग्रहणं भवति। अनन्तरम् आरण्यक ग्रन्थाः, केचन आरण्यक ग्रन्थाः वर्तन्ते, उपनिषद तो अष्टोत्तर शत यानी उपनिषदः इत्यादयः आदिपदेन अन्येऽपि ये ग्रन्थाः वर्तन्ते, तेषां सर्वेषां सामान्य ज्ञानाय, तेषां सर्वेषां ग्रन्थानां सामान्य ज्ञानाय भवता संस्कृत साहित्यस्य संक्षिप्त इतिहासः इति विषयम् अधिकृत्य शोधकार्यं कृतम्। यानी ये संस्कृत वाङ्मये जे केचन ग्रन्थाः वर्तन्ते, तेषां सामान्य ज्ञानाय भवता इति विषयं स्वीकृतं, ज्ञातम् इति विषयः स्वीकृतः। अनन्तरम् अब पुनः जो है अत्र किं कथयति कार्यं किं कृतवान् तो पश्यतु। अत्र यदि अनन्तरं यथा पश्यतु पुराणान्तर्गतं महाभारतं न आगच्छति, पुराणात् भिन्नं महाभारतं। तो महाभारतस्यापि ज्ञानम् आवश्यकं। साहित्यशास्त्रं, तो साहित्यशास्त्रं यत् वर्तते, साहित्यशास्त्रम् इत्युक्ते काव्यशास्त्रं, तो काव्यशास्त्रमपि वेदाङ्गेन आगच्छति। तो एवं क्रमेण संस्कृत साहित्यस्य संक्षिप्त इतिहासः अस्मिन् विषये संस्कृत वाङ्मये ये ग्रन्थाः वर्तन्ते, तेषां सर्वेषां ग्रन्थानाम् अत्र संक्षिप्त रूपेण इतिहासः वर्तते, ज्ञातम् इति वर्तते। तर्हि पूर्णं